येतेन सज्जवज्जेन सोत्थिदेहोतु सम्पदायेतेन सज्जवज्जेन सम्परोगो विनाशतु येतेन सज्जवज्जेन होतु ते जयमङ्गलम् बोधिसदशासेषु चक्रवालेषु देवतायस्सानं पटिगन्नन्ति यं च वेशानि आपुरे भोगामनुस्सदुद्वेगं सम्भूतं दिविदम्बयं क्षिप्रमन्तरतापेसि हरिदं दम्बनामहे यानि भूतानि समागतानि भुम्मानि वायानि वान्तरिक्षे सप्तेव भूत सुमना भवन्तु अधोऽपि सागं च शृण्वन्तु अस्माहि भूतानि सामेध सम्भे मृतं करोथ मानुषीयापचाय निवाचरतो चरन्ति ये बलिं तस्मै निरक्षत्यम्बमन्तः यं किञ्चिवृद्धं निदवाउग्रं वा सङ्ख्येषु वाय अदनं गणेदं नरो समाङ्गन्ति तथागतेन इदं विबुद्धिरदनं गणेदेन सच्चेन सुवत्योदो अयं विरागं नमदं गणेदं यदर्शका साङ्ख्यमुनिसमाहितो नदेन धम्मेन समन्ति किञ्चित् इदं विदं मे हदनं गणेदं येतेन सच्चेन सुवत्योदो यं बुद्धसिद्धो परिगणयेषु समाधिमानन्दरिगण्यमावो समाधिनाथेन सम्पूर्ण विंशति इदं विदं मे हदनं गणेदं येतेन सच्चेन सुवत्योदो ये चत्वारि एतानि युगानि हन्ति वेदाख्यनय्या सुगतस्य सावकाये तेषु दिन्नानि माफलानि इदं विसङ्गिरदनं गणेदं येतेन सच्चेन सुवत्योदो ये सुप्रयुक्ता मनसादलेन निगामिनो गोधमशासनं देवादिवाद्दामदं विकय्य धाब्दामुदारे बुधिं कुञ्जमाना इदं विसङ्गे अदनं गणेदं येतेन सच्चेन सुवत्योदो यदिन्दकीलो भगवेंसिदोषिया चतुर्विवादेयस् तदुपमां सपुरुषं वदामि यो हर्यसत्सानि अवेज्जपस्यते इदं विसङ्गे अदनं गणेदं येतेन सच्चेन सुवत्योदो ये हर्यसत्सानि विभावयन्ति गम्भीरभङ्गेन सुदेशितानि किञ्चापि देवं देवसम्भवन्तदेववङ्गन्तमं आदियन्ति इदं विसङ्गे रदनं गणेदं येतेन सच्चेन सुवत्योदो समावस्य दर्शन सम्पदाय दया सुधर्मं दैवा भवन्ति सङ्गाय दैत्ये विधिकिञ्चितं च शिलावतं वापि यदन्ति किञ्चित् चतुःपाये हि सविर्भवतो चक्षाविधानानि इदं विसङ्गे रदनं गणेदं येतेन सच्चेन उदचेतसा वा बम्बसोदस्सपतिच्छादाय बम्बनादित्यपदसौदम् इदं विसङ्गे रदनं गणेदं येतेन सच्चेन सुवत्योदो वनपगुम्बे यथा भूषितज्ञे किं मानमासे परमस्मि किं मे तदुपमं जन्मवरं गदेशयिपारगामे परमं यदाय इदं विबुद्धिरदनं गणेदं येतेन सच्चेन सुवत्योदो वरो वरन्यो वरदो वराहरो अनुत्तरो धर्मवरं गदेशयि इदं विबुद्धिरदनं गणेदं
चिन्ताय दिगे भवस्मि एकेन वेजा विरुल्ले निम्बन्दिरायदायं पदेवो इदं विसङ्गे रतनं मणिदङ्गे तेन सज्जेन सुवाद्योदु ज्ञानीदभूतानि समागतानि गुम्मानि वायानि वान्तरिक्षि तथागतं देवमनुसपूजितं बुद्धनमस्सामि सुवाद्योदु यानि च भूतानि समागतानि गुम्मानि वायानि वान्तरिक्षि तथागतं देवमनुसपूजितं धम्मं नमस्सामि सुवाद्योदु यानि च भूतानि समागतानि गुम्मानि वायानि वान्तरिक्षे तथागतं देवमनुसपूजितं संඝं नमस्सामि सुवाद्योदु येन सच्चवञ्जेन सोत्थिते होतु सर्वदा येन सच्चवञ्जेन सम्परो